श्री वेंकटेश्वराय नमः। ओ अंतराय तिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवं तन्नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये। मान्याः अस्य सत्रस्य अध्यक्षाः श्रीमन्तः कुमारवर्याः, परमादरणीयाः अस्य विश्वविद्यालयस्य कुलपतयः मूर्तिमहाभागाः, अन्येषां विश्वविद्यालयानां च कुलपतयः, तत्र सान्दीपनि वेद विश्वविद्यालय सञ्जात इदानीं मया श्रुतं वेद विश्वविद्यालयस्य अधिकारिद्वयम्, अन्ये च समुपस्थिताः विशिष्टाः आचार्याः विद्वांसः, अत्र मञ्चासीना वक्तारः, अत्रत्या विश्वविद्यालयस्य आचार्याः विद्यार्थिनः भ्रातरौ भगिन्यश्च। अहम् अत्यन्तं प्रसीदामि अद्य, यतोहि अत्र भगवतः चरणयोः पुरतः उत्थाय किमपि बालचापल्यं प्रदर्शयितुम् अयं समय लब्धः। तेषां कृपा यदि न स्यात् तर्हि कथं वाणी निस्सरेत्। अत एव भगवतः कृपया एव किञ्चित् अहं वक्तुम् अभिलषामि। वस्तुतः पूर्वतने सत्रे किञ्चित् मातृकाविषये चिन्तनं जातं, निमेषद्वयेन तद्विषये अहमपि वक्तुम् इच्छामि, यतोहि मातृकाविषये मयापि किञ्चित् कार्यं विहितम्। एकं पुस्तकम् इदानीं प्रकाश्यतां गच्छति, तदस्ति शतसाहस्रिका प्रज्ञापारमिता बौद्धग्रन्थः। तत्र 25,000,100 श्लोकाः सन्ति। स अत्यन्तं पुरातनग्रन्थः। भगवतो बुद्धस्य ये उपदेशाः सन्ति तेषां सर्वेषां प्रायशः उपदेशानां सङ्ग्रहात्मकः स ग्रन्थः। 5मे शतके ह्वेन्साङ्ग् इति अत्र उच्यते, स्वेन्जाङ्ग् इति चीनादेशे वदन्ति। तेन 5मे शतके तस्य ग्रन्थस्य अनुवादः चीनभाषायां विहितः। 12 शतके तिब्बतभाषायां तस्य ग्रन्थस्य अनुवादः जातः। दौर्भाग्यात् संस्कृतभाषायां तादृशस्य पुरातनस्य ग्रन्थस्य सम्पादनम् अपि एतावत् नासीत्। मया विगत 25 वर्षेभ्यः तत्कार्यम् इदानीं समापितं। तदर्थम् अहं बहुषु देशेषु, यथा पूर्वतः अस्माकं जट्टिपालमहोदय उक्तं इण्डिया ऑफिस लाइब्रेरी लंडन मध्ये, तत्र प्रतिद्वयं मातृका मया प्राप्ता। हार्वर्ड विश्वविद्यालये प्राप्ता, कैम्ब्रिज विश्वविद्यालये प्राप्ता, क्योटो विश्वविद्यालये, टोक्यो विश्वविद्यालये, नेपाले, पुनश्च अन्येषु स्थानेषु च मातृकाः लब्धाः। तत्र एशियाटिक सोसाइटी कलकत्ता वर्तते, तत्रापि मातृका एका मातृका आसीत्, परन्तु ते न जानन्ति स्म, दे डु नट हेव एनी कैटलॉग एक्चुअली। हर्सन महोदय आसीत् नेपाले राजदूत ब्रिटिशकाले 1920-40। तस्मिन् काले तेन अनेके ग्रन्थाः, हस्तलिखितग्रन्थाः यूरोपदेशे प्रेषिताः, केचन भारते समागताः नेपालात्। ससंग्रह तत्रापि आसीत्। मया उक्तं हर्सन महोदयस्य संग्रह अत्र अस्ति, उक्तं नास्ति। मया उक्तं यदि अन्वेषणाय मह्यम् अवकाशं प्रयच्छन्ति तर्हि अहं स्वयमेव अन्वेषणं करिष्यामि इति कृत्वा अन्ततः प्रार्थनया बहुशः रोदनं विदाय कथमपि मया स अवसरः लब्धः। दिनद्वयेन मया अनेके अप्रकाशिता अलब्धा अज्ञातसराश्च ग्रन्थाः लब्धा। तेषु एक अयमपि शतसाहस्रिका ग्रन्थः मया आनीतः ततः। There are Asiatic Society. पुनश्च
चीनदेशे अपि अनेके ग्रन्थाः सन्ति कियन्तः सन्ति भवन्तः चिन्तयितुमपि न शक्नुवन्ति अप्रकाशितः हस्तलिखितग्रन्थाः अहं बहुत्र गत्वा पश्यामि तत्र 50 लक्ष ग्रन्थाः 5 millions books are there in China, Tibet. परन्तु ते के ग्रन्थाः सन्ति तेषां सूची अद्यावधि नास्ति वयं न ज्ञातुं पारयामः तत्र के ग्रन्थाः सन्ति मया केचन ग्रन्थाः दृष्टाः सन्ति तेषु एकः ग्रन्थः अयमपि ममापि किं जातं तं ग्रन्थं प्राप्तुम् अहं यदा प्रयतितवान् तस्मिन् काले ते उक्तवन्तः वयं तु किमपि दातुं न शक्नुमः यतोहि सर्वकारस्य अनुज्ञा आवश्यकी सर्वकारः न ददाति चीनमध्ये त्रिषु स्थानेषु लासा बेजिंग पुनः शंघाई शंघाई मध्ये एक ग्रंथ मया लब्ध तत्र ते न जानन्ति स्म किम् अस्ति इति आपणे लब्धः सः ग्रन्थः मया उक्तं कियत् द्रव्येण दीयते 100 चीन इति 100 मया उक्तं एतत् किमपि कार्यं नास्ति किमपि अहं द्रष्टुम् इच्छामि 10 रूप्यकै दीयताम् पुनः बार्गेनिङ्ग् जातं यदि स अवदिश्यत् $1000 तर्हि अहं दातुम् उत्सुकः आसम् परं 50 चीनरूप्यकैः मया सः ग्रन्थः प्राप्तः पुनश्च बेजिंग नगरे एक ग्रन्थः अस्ति मया उक्तं ते न दत्तवन्तः पुनः लासा नगरम् अहं गतवान् लासा नगरे यदा अहं गतवान् तत्र किम् अपश्यं तत्र लैब्रेरियन् यदा अहं गतवान् पुस्तकाध्यक्षा एका महिला आसीत् सा उत्थाय प्रणामं कृतवती मया उक्तं किमर्थम् एवं विधीयते नै भवान् तु मम गुरुः अस्ति कथम् अहं गुरुः अस्मि नै इतः 20 वर्षपूर्वं भवान् चीनदेशम् आगत्य बेजिंग विश्वविद्यालये पाठितवान् आसीत् तस्मिन् काले अहं विद्यार्थिनी आसम् तस्मिन्नेव काले क ख ग घ इत्यादि मया पठितं तदनन्तरं संस्कृतम् अधीतं सर्वण्यदेशं गत्वा संस्कृतम् अधीतवती इदानीम् अत्र अहं पुस्तकाध्यक्षा अस्मि इति सा अवोचत् मया उक्तम् एतत् तु साधु तर्हि अयं ग्रन्थः अत्र अस्ति सा उक्तवती दातुं न शक्यते यदि अहं दद्यां सर्वकारः जानीयात् तर्हि अहं कारागृहे निक्षिप्ता स्याम् अतएव कथमपि मम जीवनं तु महत्वपूर्णं तर्हि मया उक्तं मम अपि कार्यं महत्वपूर्णं कथं भवति तर्हि सा उक्तवती प्रतिदिनं एकपृष्ठं पृष्ठद्वयं पृष्ठत्रयं वा यावत् अहं शक्नोमि तावत् अहं प्रेषयामि इति कृत्वा प्रतिदिनं कदाचित् एकं पृष्ठं कदाचित् पृष्ठद्वयम् इति कृत्वा एकवर्षेण सा एकं समग्रं ग्रन्थं प्रेषितवती एवम् आहृत्य 16 मातृकाः सङ्गृह्य स ग्रन्थः सम्पादितः इदानीं पूर्णताङ्गतः स समाप्तः पुनश्च एभि महोदय जडिपाल महोदय उक्तं रघुपञ्चिका सोऽपि ग्रन्थः नेपाले एव प्राप्तः भवति सत्यं तत्र जनद्वयं डोमिनिक गुडाल तत्र फ्रेञ्च इन्स्टिट्यूट् मध्ये अस्ति स इदानीमपि अस्ति मम मित्रमेव स पुनश्च हारुनागा आइसेक्सन स जर्मनी देशे अस्ति सोऽपि मित्रमेव द्वाभ्यामेव तस्य ग्रन्थस्य सम्पादनं विहितं स ग्रन्थः रघुपञ्चिका अस्ति स वल्लभदेवस्य अस्ति काश्मीरक वल्लभदेव अस्ति स ग्रन्थः एवं अनेके हस्तलिखितग्रन्थाः मया अपि सङ्गृहीताः सन्ति इदानीम् एकमेव निवेदनं मम अस्ति यदि अस्माभिः कर्तुं शक्यते तर्हि अस्माकं जीवनम् एतदेव इतः परं कुत्र गमिष्यामः न जानीमः कुतः वयम् आगता न कस्यापि ज्ञानम् अस्ति ये ज्ञानी न सन्ति ते अस्माकं पुरतः न सन्ति ये गता ते गता एव अत एव अस्माकं पार्श्वे यदि समयः अपि अस्ति द्रव्यमपि इदानीम् अस्ति भगवतः कृपया तद् अस्माभिः योजनीयं ये ग्रन्थाः सन्ति चीनदेशे तेषां तु इदानीं न सम्भवति परन्तु नेपाले भारते थाइलैंड देशे पुनश्च इंडोनेशिया देशे पाकिस्तान देशे तो अहं पाकिस्तानमपि गतवान् ग्रन्थम् अन्वेष्टुं ते येषु देशेषु अफगानिस्तान देशे अपि सन्ति इदानीमपि तेषां सङ्ग्रहः अस्माभिः कर्तुं शक्येत तर्हि अस्माकं महत् सौभाग्यं भवेत् भगवतः कृपा भवेत् इत्येव उक्त्वा अहं स्वविषयं प्रति गच्छामि वस्तुतः विद्याविषये वयं भवन्तः सर्वे अपि ज्ञानिनः सन्ति विद्वांसः सन्ति अहं किं ब्रूयां कदाचित् बालचापल्यम् एव स्यात् विद्याविषये बहुभिः चिन्तितं मधुसूदन सरस्वतीपादैः अपि बहुपूर्वं विद्याविषये लिखितं महिम्नस्तोत्रस्य टीकायामपि विद्याविषये तैः चिन्तितं पुनश्च पृथक्तया प्रस्थानभेद इति ग्रन्थोऽपि तैः लिखितः पुनश्च आधुनिके काले मधुसूदन ओझा महोदये अपि एकः ग्रन्थः लिखितः विद्याविषये पुनश्च अन्ये स्वामी योगीन्द्रानन्दशरणः अपि विद्याविषये ग्रन्थं लिखितवन्तः अन्येपि अनेके वैदेशिका एकः वर्तते
वैदेशिकः इदानीम् ऑस्ट्रेलिया देशे तेनापि विद्याविषये ग्रन्थः लिखितः, अमेरिका देशे एकः वर्तते तेनापि विद्याविषये चिन्तितं, सेण्डर्सन् महोदय आसीत् ऑक्सफोर्ड विश्वविद्यालये तेनापि विद्याविषये लिखितं, बहुविध लिखितं, परं कदाचित् वयम् अस्माकं संस्कृतज्ञाः संस्कृतविद्यार्थिनः विद्याविषये न चिन्तयन्ति, वयमपि तान् प्रबोधयितुम् असमर्थाः कदाचित्, यतोहि दृष्टेः अभावात्। अतः एव तस्मिन् विषये अपि अस्माभिः चिन्तनीयमिति अहं वदामि। वस्तुतः द्विविधो हि वैदिको धर्म इति भगवता आचार्येण शङ्करेण उक्तं। प्रवृत्तिलक्षणः धर्मः, निवृत्तिलक्षणश्च भगवद्गीतायाः प्रारम्भे एव तै एतद् उक्तं। प्रवृत्तिलक्षणस्य धर्मस्य ग्राहकाः मरीच्यादयः आसन्, निवृत्तिलक्षणस्य धर्मस्य ग्राहकाः सनकादयः आसन्। अतः एव द्वयोः द्विविधस्यापि वैदिकधर्मस्य रक्षणाय अस्माभिः यत्नः करणीयः इति तै बहुधा उक्तं। पुनश्च यास्काचार्येण उक्तं, सर्वे अपि जानन्ति एव, तैः सम्यक्तया प्रतिपादितं साक्षात्कृतधर्माण ऋषयो बभूवु। ऋषयः धर्माणां साक्षात्कर्तारः आसन्, अतः तेषां कृते शास्त्राणाम् आवश्यकता नासीत्। ते अवरेभ्य मन्त्रान् सम्प्रादुः। ये अवराः आसन्, किञ्चित् अज्ञानिनः आसन्, तादृशा साक्षात्कृतधर्माण न आसन्, तेषां कृते तैः मन्त्राणां दानं विहितं। ततोपि अन्ये आगता मन्त्राणामपि ज्ञानाय असमर्था तेषां कृते वेदानाम् उपदेशं चक्रु ऋषयः। वेदानामपि ज्ञातार विरला सञ्जात, तेषां कृते पुनः अङ्गानां वेदाङ्गानाम् इत्थम् अष्टादश विद्यानाम् उपदेश इति भगवता यास्काचार्येण उक्तम्। अस्माकं वस्तुतः प्रथमः कोशः वैदिककोशः निघण्टु, तत्र च यास्काचार्याणां भाष्यम् इति महत् सौभाग्यम् अस्माकं पुरतः अस्ति। अतः एव अष्टादश विद्याः प्राय अत्यन्तं प्रसिद्धाः वर्तन्ते। पुराण न्यायमीमांसा धर्मशास्त्राङ्गमिश्रिता वेदास्थानानि विद्यानां धर्मस्य च चतुर्दश इति। पुनश्च आयुर्वेद, धनुर्वेद, गन्धर्ववेद, अर्थशास्त्रम् इति चत्वारः अष्टादश विद्याः एवं सर्वत्र प्रसिद्धाः। परन्तु किम् इमा एव विद्याः, यथा एव विद्यास्थानानि, इमानि एव विद्यास्थानानि नहीं। वेदबाह्यप्रस्थानानि अपि सन्ति तत्र, यथा बौद्धानां प्रस्थानानि, जैनानां प्रस्थानानि, चार्वाकाणां प्रस्थानं, तत्र श्वेताम्बर दिगम्बरयोः प्रस्थानानि, एवं कृत्वा तत्रापि प्रस्थानानां न्यूनता नास्ति। केचन एवं चिन्तयन्ति तेषां प्रस्थानानां किं कार्यं नहीं, कार्यम् अस्ति। तत्र ग्रहितृभेदात्, शिष्यभेदात्, स्थानभेदात्, कालभेदात् च विषयाणां बाहुल्येन तेषां ग्रहणम् आवश्यकं, तेषां ग्राहकाः भवन्ति। यथा म्लेच्छप्रस्थानानि अपि इदानीं सन्ति, तेषाम् अपि ग्राहकाः सन्ति। वयमपि इदानीं म्लेच्छा एव सञ्जाता, यतोहि म्लेच्छभाषां विना अस्माकं भाषणमेव न भवितुं शक्नोति। कदाचित् तु संस्कृतज्ञानम् एवं जातम्, अहं तु प्रायः प्रयत्नं करोमि, यदा भारतवर्षे भवामि तदा आङ्ग्लशब्दाः न आगच्छेयुः मुखात् इति प्रयत्नं करोमि, तथापि आगच्छन्ति। यदा म्लेच्छानां देशे गम्यते तत्र तु भवतु म्लेच्छवद् अस्माभिः क्रियते व्यवहारः, पथि शूद्रवद् आचरेत् म्लेच्छवद् आचरेत् इदानीं सञ्जातं। परं भारतवर्षे तु मुखात् म्लेच्छशब्दाः न म्लेच्छितव इति महाभाष्यकारेण उक्तं। परन्तु अस्माकं दौर्भाग्यात् जातम्, अस्माकं समग्र अपि शिक्षा म्लेच्छशिक्षायाम् आधारिता वर्तते, अत एव अस्माकम् एतत् जायते। भवतु। पुनश्च अत्र एतत् प्रसिद्धतमं यद् अष्टादश विद्या भारतवर्षे प्राचीनकालात् आरभ्य अद्यावधि अधीयन्ते। निगमेषु आगमेषु च सन्ति निर्दिष्टा अनेकाः सुविद्याः, याभिर्वयमपि अद्यापि जीवामः। चतुष्षष्टि कलाविद्या शैवागमेषु प्रसिद्धाः। पुनः पंचषष्टि विद्या विभिन्न शास्त्रेषु प्रसिद्धाः, तथैव लोके अपि दृश्यन्ते। वेदेषु सन्ति विज्ञानानि, विज्ञानं नाम पूर्वं कुलपतिभिः अन्यैश्च विद्वद्भिः उक्तमेव, तत् सैन्स् इति न विचारणीयं।
तानि च विद्या नाम्नैव प्रथितानि बोद्धव्यम् अस्मत् सम्प्रदायानुयायिभिः। वयं कदाचित् चिन्तयामो यदत्र विज्ञानमिति यथा अधुना भौतिकविज्ञानस्य परिस्थितिर्विलोक्यते तथैव इति न चिन्तनीयम्। विज्ञानं नाम ज्ञानं, विज्ञानं शिल्पशास्त्रयो इति प्रथितमेव, अतो द्विधा अत्र स्वीकरणीयम् अस्माभिः इति चिन्त्यते। वस्तुतः भारतवर्षे याः विद्याः आसन्, याश्च विद्याः सन्ति, ताः सर्वा अपि ईश्वरात्, तदीया अवतारात् वा अथवा गुरुपरम्परया समागताः सन्ति। पश्यन्तु, पुराणानां रचयिता भगवान् वेदव्यासः, स अवतारभूतः। श्रीमद्भागवते 24 अवतारेषु भगवान् वेदव्यासस्य अपि अवताररूपेण स्वीकृतः। अतः यत्किमपि विज्ञानतत्त्वं शास्त्रेषु लभ्यते तत्सर्वं तस्मादेव ईश्वरात् आगता इत्यत्र नास्ति सन्देहः। यथा शैवशास्त्रम् आगतं शिवभक्तेभ्यो गतञ्च गिरिजामुखम् इति अस्ति एव, तथैव बौद्धशास्त्रमपि तथैव आगतं बुद्धवक्त्राच्च गतं च शिष्यसम्मुखम् इत्यादि किमपि तत्र लभ्यते। यद्यपि ऋषय ग्रन्थकर्तारो मन्त्रदातारो वा सन्ति वयं जानीमः, तथापि तेषु ऋषिषु यज्विज्ञानं समागतं तेभ्यश्च यदत्र ग्रन्थमाध्यमेन निगमागमग्रन्थराशिमाध्यमेन समागतं तत्खलु सर्वमपि विद्याजातं विज्ञानमेव। अतो वेदेषु आगमेषु च यज्ज्ञानं तद् अधिकृत्य इह विषयान् विचारान् वा प्रस्तुतुं प्रयतिष्ये। समयस्य न्यूनता वर्तते, अहं जानामि, द्वयोः विद्यद्वरेण्ययोः अस्माभिः श्रोतव्यं, तथापि संक्षिप्य अहं वदामि। सर्वम् आधृत्य मया तु चिन्तितं 200 विद्या इदानीमपि अस्माकम् अध्ययनपथे सन्ति, वयं जानीमः। परन्तु प्रायशः ताः विद्याः लोके विलोक्यन्ते। यथा सर्प दशति, मन्त्रद्वारा अस्मत् ग्रामे एव सन्ति तादृशा जना। अहम् अत्रैव अस्मि, एकेन महता सर्पेण विषपूर्णेन सर्पेण मम पादे एकदा बाल्यकाले एव अहम् आहत, तेन विषः समग्रे शरीरे आगत। ते सद्य आगत्य मन्त्रेण एकहोराया सर्वं निस्सारितवन्तः। अद्य अहम् अत्र भवतां पुरतः अस्मि, तस्यैव मन्त्र तस्यैव जनस्य प्रभावः अत्र अस्मि, अन्यथा अहम् अत्र न भवेयम्। अतएव एकदा जन्डिस् पीलिया इति उच्यते लोके, जन्डिस् कामलकम् इति। अहं तेन रोगेण ग्रस्त, एकेन उक्तं वाराणस्याम् आसं तदानीं, तस्मिन् काले किमपि नास्ति आगम्यताम् इति किमपि मन्त्रं पठित्वा तेन कमपि मन्त्रं पठित्वा तेन जलं मम हस्ते एवं कृत्वा दत्तं। मम द्वयोः हस्तयोर्मध्ये जलं तेन पातितं, स रोगः समाप्तः एव। किम् इयं विद्या नास्ति वा? अस्ति। एवं विधा अनेकाः विद्याः। तदनन्तरम् अहं तु एवं विधान् अपि जानामि अद्यापि भारते नेपाले च सन्ति ये आभिः विद्याभिः पूर्णाः, किमपि कर्तुं समर्थाः, परन्तु न कुर्वन्ति। यतोहि तेषामपि सीमा वर्तते। सीम्नः पारं विद्वांसः योगिनः साधकाः न गच्छन्ति। अत्र मया तु अत्र एवं विधा चिन्तितं 6 कल्पविद्या, 18 संहिताविद्याः, 64 तन्त्रविद्याः, 10 यामलविद्याः, 8 डामरविद्याः। एतेषामपि मणिप्रभावेण, मन्त्रप्रभावेण, औषधप्रभावेण सहस्रशो भेदाः सन्ति। अभिचारकर्मसु मारणप्रयोगेषु च या विद्या प्रयुज्यते सा खलु डामरविद्या अथवा यामलविद्या इति उच्यते। यया विद्यया वृष्टि कार्यते सा खलु विद्या नैमित्तिकी उच्यते। अत्र एकः कालीबाबा अस्ति, इदानीमपि नेपाले भारते सर्वत्र गच्छति आगच्छति। अहमपि कदाचित् तेन सह मिलितुं गच्छामि। गतवर्षे एव हरियाणाप्रदेशे वृष्टिः नाभूत्। स उक्तवान्, अहं यज्ञं कृत्वा एकेन दिनेन वृष्टिं कारयामि। अनेके जनाः आगताः, तस्य अनेके भक्ताः। स उक्तवान्, मोबाइल इत्यादिकं यत्किमपि वस्तु जातमस्ति दूरे स्थापयन्तु, वृष्टिः भविष्यति। किमपि वृष्टेः कारणं किमपि नासीत्। तेन यज्ञः प्रारब्धः, होराद्वयेन महती वृष्टिः सञ्जाता, महती, कल्पयितुं न शक्यते तथा वृष्टिः। इदानीमपि जनाः सन्ति कारयितुं शक्नुवन्ति। स इदानीमपि यत्किमपि कारयितुं शक्नोति। यया उपासना विधीयते ता आम्नाय भेदेन षड्विधाः सन्ति।
विद्याः ऊर्ध्व पूर्व ऊर्ध्व पूर्व दक्षिण पश्चिम वाम अधरभेदैः इमाः विद्याः सन्ति। यथा ऊर्ध्व आम्नाय योग विद्या विद्यते, पूर्व आम्नाय यज्ञः यज्ञविद्या वा, दक्षिण आम्नाय स्मार्त विद्याः, पश्चिम आम्नाय यवनं लेत्स विद्याः, वाम आम्नाय पंचमकार। यथा तांत्रिकाः विशेषतः बौद्ध तांत्रिका कापालिकाश्च तत् कुर्वन्ति। पंचमकार विषय जानन्ति एव, मुद्रा मैथुन इत्यादि। मांस मत्स्य मांस मैथुन इत्यादि मुद्रा इमं पंचविधा मकाराः। पुनः अधर विद्या नाम्ना अघोर विद्या, अघोर विद्याया साधका अनेके सन्ति। तेषु एक महान् साधक मम मित्रं डॉक्टर त्यागीनाथ अस्ति। काष्ठमण्डपस्य श्मशानघट्टे वसति स। इदानीं तु हिमालये कतिपय वर्षेभ्यः स हिमालये वर्तते, हिमालयं गतवान्, इदानीं प्रत्यावर्ति। स वैज्ञानिकः, नासायाम् आसीत् कदाचित्, स अघोरी वर्तते। एकदा अहं गत तं मिलितुं प्रातः एव, काशीनाथ त्वम् आगत, अद्य तु बुभुक्षा त्वयि बाधते, अहं किञ्चित् भोजनं मया उक्तं किं दीयते, अहं तु भवतः हस्तात् किमपि न खादामि। नहीं अत्र किमपि नास्ति, मांसं मनुष्य मांसं वर्तते, तद् अहम् अन्नरूपेण यद् इच्छति तत् करोमि। सद्य तेन मिष्टान्नरूपेण परिवर्तितं। मया उक्तं भो अहं तु एतत् न यतोहि कारणमपि जानामि कार्यमपि जानामि, उभयम् अहं जानामि, अहं कथं खादितुं शक्नुयाम्, अहं न। पुनः तेन उक्तम् अयं ब्राह्मणः न खादति, किं करणीयं। प्रातःकाले आगत मम गृहे, गृहं नाम श्मशानघट्ट एव, गुफा, तत्र गुफा वर्तते एका। भवन्तः जानन्ति काष्ठमण्डलस्य पशुपतिनिचै तत्र यत्र घट्ट वर्तते, चिताः ज्वलन्ति प्रायशः प्रतिदिनं शताधिका। तेन तस्य शिष्यः प्रेषित आपणं दुग्धं चायपत्रं पुनः वर्तनानि नवीनानि आनीय निर्माय अयं चायं पातयितव्य इति तेन आदिष्ट। तस्य शिष्येण सर्वं कृतम्, अहम् एतत् जानामि। एका माता इदानीमपि कदाचित् वर्षे एकवारं वारद्वयं वा हिमालयात् मम गृहम् आगच्छति। कदाचित् यदा अहम् अनुष्ठानकाले भवामि तस्मिन् काले सा आगच्छति। सा प्रायशः 500 वर्षाधिका वर्तते योगिनी। सा एकदा गत वर्षे एव नवरात्रे आगत्य अहं दुर्गापाठे आसं। सा उक्तवती पुत्र अहं तु किञ्चित् दुर्गापाठं श्रोतुम् इच्छामि, दुर्गासप्तशतीम् अहं श्रावितवान्। पुनः महिम्नस्तोत्रं श्रोतुम् उद्युक्ता, अहं तदपि कृतवान्। तदनन्तरं सा उक्तवती अहं किञ्चित् भुक्त्वा गच्छामि, 6 मासेभ्यः किमपि न भुक्तं मया। अस्तु अहं निर्मामि। भोजनं मया निर्मितम्, अहम् एकाकी आसं गृहे। सा उक्तवती भवतः गृहे व्यञ्जनं नास्ति, शाकः। अहं हिमालयं गत्वा सद्य शाकम् आनयामि, तत् सिद्धं करोतु। सा 15 निमेषेषु आगतवती, अन्तर्ध्यानेन गत्वा आगतवती। तस्य लम्बायमान जटाः सन्ति, सर्वापि जटाः क्लिन्नाः आसन्। हिमालयस्य शाकम् आनीय दत्तवती। लवणं मा पातय इति लवणस्य निषेधं कृतवती। अहं शाल्यन्नं तस्यै दत्वा भोजितवान्। तदनन्तरं सा निर्गता। अत्रैव एका माता वर्तते भवतां समीपे एव। सा विगत 60 वर्षेभ्यः, इदानीं तस्याः वयः भवति 82 भवति। लीलामाता सा इदानीं मध्यप्रदेशस्य यत्र भगवतः शङ्करस्य प्रतिमा स्थापिता, किं तत् स्थानम्? ओङ्कारेश्वर। आम्, ओङ्कारेश्वरे एव सा तिष्ठति। अन्तर्ध्यानेन क्वचित् गच्छति आगच्छति। सा जलमपि न गृहीतवती विगत 60 वर्षेभ्यः। एवं सा अत्रैव अस्ति। एवं विधा अनेके जनाः, अहम् इदानीमपि वाराणस्यामपि केचन सन्ति, काष्ठमण्डपे सन्ति, हिमालयेषु यत्र कुत्रापि गम्यते एवं विधा जनाः इदानीमपि लभ्यन्ते। अनेन किं ज्ञायते, इमाः विद्याः अद्यापि सन्ति भारतवर्षे, परन्तु अस्माकं या विद्यापरम्परा अथवा विद्यालयेषु वयं यत् पठामः तत्र भिन्नतया पठामः पाठयामः। अस्माकं विश्वविद्यालयेषु यदि एवंविध केन्द्राणि स्थाप्यन्ते, पुनश्च तत्र यदि एवंविधाः शिक्षाः दीयेयुः, कदाचित् ते अस्माकं सन्ततयः ताः सन्ततयः जानीयुः इति अहं चिन्तयामि। पुनश्च अस्माकं किञ्चित्
कियत् कालं किञ्चित् 10 निमेषेण 10 मिनिट्स् जस्ट इट्स ओके 5 निमेष निमेषद्वयम् अस्तु एवं विधा विद्याः सन्ति यथा विभिन्न विद्याः एतासां विद्यानाम् अध्ययनेन एतासां परम्परायाः या परम्परा अस्ति तस्या परम्परायाः संरक्षणम् अध्ययनम् अन्वेषणं च अस्माकं कर्तव्यम् अन्यथा जीवनं तु गच्छति एव कुतः वयम् आगता इति न जानीमः कुत्र गन्तव्यम् इत्यपि न जानीमः मध्ये अत्र स्म कानि कियन्तः लोकाः सन्ति किमपि न जानीमः अतएव अत्र यत् जीवनं प्राप्तं तदेव अस्माकं मूल्यम् अस्ति अस्माकं पार्श्वे धनं किम् अस्ति धनं एतत् शरीरमेव इन्द्रियाणि एव अन्यत् किमपि नास्ति यस्मिन् दिने एतत् पतति समाप्तम् अस्माकं धनं यावत् एतत् धनम् अस्ति तावत् अस्माभिः किमपि कर्तव्यमिति अहं विनिवेद्य भवन्तः सर्वे अपि भवत्यश्च सर्वा अपि अत्यन्तं शान्त्या धैर्येण श्रुतवत्यः धन्यवादे भूषयामि नमो नमः धन्यवादः नहीं तथा नास्ति तथा किमपि ज्ञानं विद्या एकमेव भिन्नं नास्ति तत्तु अस्ति तदस्ति आम् तत्र ईशोपनिषदे अस्ति वेदे विविधेषु स्थानेषु अपि विद्याशब्दबाहुल्येन व्यवहृता वर्तते अतः विज्ञानं तु अनन्तरं विज्ञानशब्दस्य प्रयोगः परन्तु साइंस इति शब्दस्य विज्ञानद्वारा तस्य अनुवादः न युज्यते साइंस इत्यस्य विद्या एव तस्य सुष्ठु अनुवादः स्यात् इति मम मतम् अस्ति अस्तु नमामि